शिवाभ्यां नवयौवनाभ्या परस्पराश्लिष्टवपुर्धराभ्याम् नगेन्द्रकन्या वृषकेतनाभ्याम् नमो नमः शङ्करपार्वतीभ्याम् नमः शिवाभ्याम् नमस्कृताभीष्टवरप्रदाभ्याम् नारायणेनार्चितपादुकाभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां वृषवाहनाभ्याम् विष्णु ीविष्णु इन्द्रसुपूजिताभ्याम् विभूतिपाटीरविलेपनाभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् जगदीश्वरा जगद्पतिभ्याम् जयविग्रहाभ्याम् जम्भारिमुख्यैरभिवन्दिताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् परमौषधाभ्याम् पञ्चाक्षरी पञ्चररञ्जिताभ्याम् प्रपञ्चसृष्टिस्थितिसंहृताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्करा नमो नमः शङ्कर पार्वतीभ्याम् नम शिवाभ्याम् कलिनाशनाभ्याम् कङ्कारकल्याणवपुद्धराभ्याम् कैलासशैलस्ति नमो नमः शङ्कर पार्वतीभ्या नमः शिवाभ्याम् अशुभापहाभ्याम् अशेष लोकैक विशेषिताभ्याम् अकुण्ठिताभ्याम् स्मृति संवृतम् शङ्खम् चक्रायुधारिणम् महावीरं महावीरम् नमामीर्णमुक्तये आश्चर्यमेतदभिवीक्षितु काम एषः राज्ञा सहैव निरगत् प्रथित प्रभावः क्षेत्रम् च कूटवति सुन्दरमाप श्रीनारसिंह जगतः कुरु नमो नमः शङ्करवारीर्या नमः शिवाभ्यां विषमेक्षणाभ्याम् बिल्वच्छदा मल्लिकदामवृद्ध्या शोभावती शान्तवतीश्वराभ्याम् नमो पार्वती नमः शिवाभ्याम् पशुपालकाभ्याम् जगत्रै रक्षणभद्रभ्याम् समस्तदेवासुरपूजिताभ्याम् नमो नमः शङ्कर पार्वती